So for the pleasure of our Guru, for all the devotees of the Lord, for Sri Krishna Chandra Bhagavan and all his eternal associates, let us all engage all our physical energy, mental faculties, everything in vibrating the sacred Bhagavad Gita on today, the birthday of Bhagavad Gita. Chapter 1. Adhan prathamo adhyayah dhritarashtra uvacham dharma kshetre kurukshetre samam vetayuyutsavah mamaka kurvata sanjaya Sanjaya uvacha drishtva tu pandavanikam vyudham duryodhanastada acharyam upasangamya raja vachanam abravit pashyaitam panduputranam Acharya Mahatim Chamum Vyudham Drupada Putrena Tava Shishyena Dhimata Atra Shura Maheshwasa Dhimarjuna Samayudhim Yuyudhano Viratascha Drupadascha Maharatha Drishta Ketuschekitanaha Kashirajascha Viryavan Purujit Kunti Bhojascha Shaibyascha Narapungavaha Yudha Vikranta Uttamaujaschcha Viryavan Saubhagyascha Sarva Eva Maharathaha Asmakam tu Vishishtaye Tan Nibodhadvijottaman Nayakamam Sainyasya Samjnartam tan bravimiten Bhavan Bhishmascha Karnascha Kripascha Samitindrayahan Ashvathama Vikarnascha Saumadattistathaivachan Anye cha bahavashura Madardhe tyakta jivitaha Nana shastra praharanaha Sarve yuddha visharadana Aparyaptam tadasmakam Balam bhishma virarchitam Paryaptam tridhametesham Balam bhima virarchitam Ayaneshu cha sarveshu Yatha bhagam avasthitaha Bhishmam neva virarchantu Bhavantah sarva evahim Tasya sandanayan harasham Kuru vridha pitamaha Simhanadam vinandyo chaihi Shankhan dadma pratapavan Tata shankascha bheryascha Panavanaka gomukha Sahasaivabhyaham yanta Sashamdastu mulo bhavat Tata shvetairhayair Mahati syandane stita Madhava pandavaschaiva Vindhya shankha pradadmatuh Panchajanyam harshikesho Deva
प्रदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहुः शङ्खां दद्मो पृथक् पृथक् सघोषोधर्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो अभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युतं यावन्देतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यं यस्मिन्ननसमुद्यमे योत्स्यमानानवेक्षेऽहं या एते अत्र समागताः भारतराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रिया चिकीर्षवः सञ्जय उवाच एवं मुक्तो हृषीकेशो गुडाकेशेन भारतं सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यहितान् समावेतान् कुरूणिति तत्रापश्यत् स्थितान् पार्थः पितॄणथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीन् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मां गात्राणि मुखं च परिशुष्यते वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं श्रंसते हस्तात् त्वच्चैव परिदन्त्यते न च शक्नोम्यवस्थातुं ब्रह्मतीव च मे मनः
निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यातितरं पुत्रास् तथैव च पितामहाः मातुला श्वशुरा पौत्राः श्यालसम्बन्धिनस्तथा एतान्नहं तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वा एतानाततायिनः तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखेन स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्ता पिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यानुशुश्रुमा अहो बतं महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तं स्वजनमुद्यताः यदि मामप्रतीकारम् अशास्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्यस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवं मुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः इति श्रीमहाभारते शतसाहस्र्यां संहितायां वयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमो अध्यायः. Chapter 2. Are we ready?
Okay, now I'm going to start a little bit faster than earlier, otherwise we'll never finish. Now you all should be a little, excuse me, should be a little warmed up now, huh? Adha dvitiyo adhyayah Sanjaya uvada tam tatha kripaya vishtam ashru purnakuletshanam vishidantam idam vakyam uvacha madhusudana Shri Bhagavan uvacha Kutastva kashmaram medam vishame samupasthitam anarya jushtam asvargyam akirtikaram arjuna klaibyam asmagam apardha naitatvayupapadyate kshudram hridaya daurbalyam Tyakto tishta parantapam Arjuna uvacha Katham bhishmam aham sankhye Dronam cha madhusudana Ishubhi pratiyotsyami Pujadha vadisudana Guruna hatvahi mahanubhavan Shreyo bhoktam bhaikshyamapi haloke Hatvartha kamamstu guru nihaiva Bhunjiya bhogan rudhira pradigdhan Na chaitad vidmah kataran no gariyo Yadva jaye maya divano jaye yuko Yane vahatva na jiji vishamas Te avastita pramukhe dhartarashtraham Karpanya doshopahata svabhavaha Prachami tvam dharma samudha chetaha Yathreyasyanischitam bruhitanme Shishyaste aham sadhi mam tvam prapannam Nahi prapashyami mama panudyat Yachokam uchoshanam indriyanam Avapya bhuma vasapadnam vrindam Rajyam suranam sadhipatyam Sanjaya uvacha Evam muktva hrishikesham Gudakesha parantapaha Na yotsya eti govindam Uktva tushnim bhabhuvaha Tam uvacha hrishikeshaha Prahasanneva bharatam Senayorum bhayor madhye Vishidantam idam vachaham Shri Bhagavan uvacha Asocyanan vasochastvam Prajnavadamscha bhashase Gatasu nagatasumscha Nanu shochanti panditaha Natvevaham jatu nasam Natvam nime janadhipaha Na chaiva na bhavishyamaha Sarve vayam mata param Dehino asmin yatha dehe Kaumaram yauvanam jara Tatha dehantara praptir Dhiras tatra namohyati Matra sparshastu kaunteya Shitoshna sukha dukkhadaha Agama payino anityas Tam stitishasva bharata Yam hi navyadhayanti ete Purusham purusharashabha Samadhugha sugambhiram Soamrittatvaya kalpate Na sato vidyate bhavo Na bhavo vidyate sataha Ubhayorapi drishto antas Tvanayos tattvadarshibhihi Avinashitu tadvindhi Yena sarvamidantatam
विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवान्त इमे देहा नित्यस्योक्तशरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदां विनाशिनं नित्यं य एनम् अजमं व्ययं कथं स पुरुषं पार्थ तं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवामि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवामि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं वेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो अशोष्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं वेदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्मामृतस्य च तस्मादपरिहार्ये अर्धे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भामृता अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति शृण्वन्ति एनम् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यादियुधाश्रेयो अन्यात् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारं पावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमेमं धर्म्यां संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते भयादृणादुपरतं मंस्यन्ते त्वां महारथाः त्वं बाहुमाहो भूत्वा यास्यसि लाघवम् अवाच्य वादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो
दुःखतरं नु किं हतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखा दुःखे समे कृत्वा लाभालाभौ जयाजयौ हतो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्ताञ्जया पार्थ कर्म बन्धं प्रहास्यसि नेहाभिक्रमनाशोऽसि प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयान् व्यवसायात्मिका बुद्धिर् एकेह कुरु नन्दन बहुशखा ह्यनन्तश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यभिष्टितः वेदवादरताः पार्थ नान्यदस्तीति वारिणः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेषबाहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यपरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छा कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा धनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् मोहकलेलं बुद्धिर्व्यतितरेष्यति तदा गन्तासि निर्वेदं श्रोतं वस्य श्रुतस्य च प्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थिताधि किं प्रभाषेत किं मा स्थिता व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्
गतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते स्वानुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः तथा धीर्मुनिरुच्यते यर्सर्वत्राणभिस्नेहस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यन्ता संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यत्ततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता प्लीज क्लैप ध्यायतो विषयान् पुंसः संगस्तेषुपजायते वेरी नाइस संगात् संजायते कामः कामात् क्रोधो अभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशो बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तद्दस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणम् अचलप्रतिष्ठं समुद्रमापप्रविशन्ति यद्वत् तद्वत् कामायां प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामीम् विहाय कामयः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकाले अपि ब्रह्म निर्वाणमृच्छति इति श्रीमहाभारते शतसाहस्र्यां संहितायां वयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयो अध्यायः। Jai Srimad Bhagavad Gita chapter 2 ki. Now chapter 3. Everyone ready? 1, 2, chapter 3. What page is it? What page is it? 102. Children, at least you can turn the page even if you don't chant. Huh? You can practice your counting. 102. Atha tritiyo adhyayah Arjuna uvacha Jayasi chet karmanaste mata buddhirjanardana Tatkin karmani ghore mam niyojayasi kesava Vyamishreneva vakyena buddhim mohayasiva me Tadekam vadanischittya yena shreyo ahamanuyam Shri Bhagavan uvacha Loke asmin dvividha nishtha Pura proktamayanagham Jnana yogena sankhyanam Karma yogena yoginam Na karmanam narambhan Naishkarmyam purusho ashnute Na cha sanyasana deva Siddhim samadhigacchati Na hi kaschit kshanam api Jatu tishthatya karma krit Karyate hyavasah karma Sarva prakrti jair gunai clap Karmendriyani samyamya Ya aste manasa smaran Indriyartan vimudhatma Mithyachara sa uchyate Yastvindriyani manasa Niyamya rabhate arjuna Karmendriyahi karma yogam Asakta sa visheshyate Niyatam kuru karmatvam Karma jyayo ya karmanaha Sharira yatra pichate Na prasiddhyeda karmanaha Yajñarthat karmano anyatra Loko ayam karma bandhanaha Tadardham karma kandeya Mukta sangha samachara Saha yajña praja srishtva Purovasa prajapatih Anena prasavishyadhvam Esha vo astvishtakamadu Devan bhavayatanena Te deva bhavayantu vaha Parasparam bhavayantaha Shreyah param avapsyadha Ishtan bhogan hi vo deva Dasyante Dattana pradayaibhyo Yo bhunte sthena eva saha Yajña shishtashena santo Mujyante sarva kilvishaihi Bhunjate te tvagham papa Ye pachanti atma karanad Annad bhavanti bhutani Parjanyadanna sambhavaha Yajñad bhavati parjanyo Yajñah karma samudbhavaha Karmam brahmodbhavam vidhi Brahmakshara samudbhavam Tasmat sarvagatam brahma Nityam yajñe pratishtitam Evam pravartitam chakram Nanatayati yayaha Aghayurindriyaramo Mogham partha sajivati
यस्त्वात्मा रतिरेव स्याद् आत्मतृप्तश्च मानवः आत्मन्येवासन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तसततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् गतमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्परं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्ध एव च कर्मणि यदीयः न वर्धेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोका कुर्यान् कर्मचेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि मां प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जानायेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमुक्तानां कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणकर्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा Louder. Louder. Ye tvedatavyasuyanto nanutishtanti me matam sarvajnana vimudhamstan viddhi nashtana chetasaha sadrisham cheshtate svasyah prakrte jnanavanapi prakrtimyanti bhutani nigraha kim karishyate indriyasyendriyasyarthe ragadveshau vyavasthitau tayornavashamagachet tauhyasya paripanthina shreyan swadharmo vigunaha paradharmat swanushtitat Swadharme nidhanam shreyaha
परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विध्येनं इह वैरिणं धूमेन म्रियते वह्निर्यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेन दमावृतम् आवृत्तं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च। एवरीवन इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानम् आवृत्य देनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं louder. Very good. Manasastu parabuddhir yo buddhe paratastu saha evam buddhe param buddhva samstabhyatmanamaatmana jahi shatram mahabaho kamarupam durasadam. इति श्री महाभारते शतसाहस्र्यां संहितायां वयासिक्यां भीष्म पर्वणे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयो अध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनोरिक्ष्वाकवे अब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः समकाले नेह महता योगो नष्टः परन्तप। वेरी गुड। सा एव वायं मया ते अद्य योग प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे।
जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन तीर्थरागभयक्रोधः मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्या कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा एते मां यो अभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम् अकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे अशुभान् कर्मणो ह्यापि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यान् गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः सम्बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुद्धाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्तः सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतः सङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना एवरीवन दैवं नेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाणि अन्ये निषुजुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणाकर्माणि चापरे आत्मसंयम
योगाग्नौ भुङ्क्वति ज्ञानदीपिते गम्यायज्ञस्ततो यज्ञा योगो यज्ञस्तमापरे स्वाध्यायज्ञानयज्ञश्च यथा संस्थितमन्वता अपाने दुर्वति प्राणं प्राणे अपानं तथान्तरे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतं भुजो यान्ति ब्रह्मसनातनं नायं लोके अस्य अन्यस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे एवं ज्ञात्वा विमोक्ष्यसे ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परे प्रश्नेन सेवयेन् उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृद्धिनं सन्तरिष्यसि यथैधांसि समिद्धो अग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगात् loudly tasmadajnanasambhutam hridsthan jnanasinaatmanah chidvainam samshayam yogam atishthotitham bharata iti Shri Mahabharate Shatasahasriyam Samhitayam Vayasikyam Bhishma Parvane Srimad Gita Supanishad Atha Panchamo Adhyayah Arjuna Uvacha Sannyasam Karmanam Krishna Punaryogam Cha Samsasi Yajreya Etayorekam Tanme Bruhi Sunishchitam Shri Bhagavan Uvacha Sannyasa Karma Yogascha
निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशेष्यते ज्ञेयः स नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षते निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकम् अप्यस्थितः सम्यक् उभयोर्विन्दते फलम् यत् सांख्यै प्रायप्ते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखं माप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसर्जन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैः योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वा कर्माणि मनसा क्लप्सन्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यति जान्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषां मादित्यवज्ञानं प्रकाशयति तत्परं तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने तैर्जितं सर्वो प्रियं स्थिरा बुद्धिरसम्मूढो ब्रह्म विब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखम्
ससुखी नरः यो अन्तःसुखोऽन्तरारामस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते वेदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुश्चैतन्ये भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणा यतेन्द्रियं मनोबुद्धिर्मुनिर्मोक्षपरायणः विगते चाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति श्रीमहाभारते शतसाहस्र्यां संहितायां वयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमो अध्यायः। श्रीमद्भगवद्गीता की